प्रिय प्रेक्षकाः नमस्ते। अहम् अत्र श्रीमद वेदव्यासेन विरचितायाः भगवद्गीतायाः अर्जुनविषादयोगमिति प्रथम अध्यायस्य 20तमः श्लोकः पठामि। अथ व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वज प्रवृत्ते शस्त्रसम्पादे धनुरुद्यम्य पाण्डवः ऋषिकेशं तदा वाक्यम् इदमाह महीपदे। श्लोकस्य पदच्छेदः। अथ व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पादे धनुः उद्यम्य पाण्डवः ऋषिकेशं तदा वाक्यम् इदम् आह महीपदे। अथ श्लोकस्य अस्य अन्वयः। हे महीपदे, अथ कपिध्वजः पाण्डवः व्यवस्थितान् धार्तराष्ट्रान् दृष्ट्वा शस्त्रसम्पादे प्रवृत्ते धनुः उद्यम्य तदा ऋषिकेशम् इदं वाक्यम् आह। अस्य सारांशः। राजानं धृतराष्ट्रं प्रति सञ्जयः इत्थं ब्रवीति। हे राजन्, अनन्तरं कपिध्वजः अर्जुनः युद्धसन्नद्धान् कौरवान् दृष्ट्वा आयुधप्रयोगविषये युद्धे इत्यर्थः युद्धे समागते सति स्वस्य गाण्डीवधनुः उत्थाप्य भगवन्तं कृष्णं प्रति इत्थम् उवाच। धन्यवादः।